ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಮಾಸಿಕ ದುರ್ಗಾಷ್ಟಮಿ. ಮಾಸಿಕ ದುರ್ಗಾಷ್ಟಮಿಯನ್ನು ಯಾಕೆ ಆಚರಿಸಲಾಗುತ್ತದೆ ಎಂದು ಈ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳ್ತೇನೆ. ಇವತ್ತು ನಾನು ಶ್ರೀ ದುರ್ಗಾ ತಾಯಿಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸುತ್ತಿದ್ದೇನೆ. ಈ ಮಂತ್ರ ನಮಗೆ ಸ್ಕಂದ ಪುರಾಣದಲ್ಲಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಸ್ಕಂದ ದೇವರೇ ಶ್ರೀ ನಾರದ ಮಹರ್ಷಿಗಳಿಗೆ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಪೂರ್ತಿ 108 ಬಾರಿ ಭಕ್ತಿ ವಿಶ್ವಾಸದಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ಕೇಳಿದ್ರೆ ದುರ್ಗಾ ತಾಯಿಯ ಅಪಾರ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ. 3 ಪಟ್ಟು ಅಧಿಕ ಪುಣ್ಯ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ವಿಘ್ನಗಳು ನಾಶವಾಗುತ್ತವೆ. ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಮತ್ತು ಅಪಾರ ಕೀರ್ತಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಈಗ ಮಾಸಿಕ ದುರ್ಗಾಷ್ಟಮಿಯನ್ನು ಯಾಕೆ ಆಚರಿಸಬೇಕು ಅನ್ನುವ ಪ್ರಶ್ನೆಗೆ ಉತ್ತರ ಹೀಗಿದೆ. ಅಷ್ಟಮಿಯ ದಿನದಂದು ಶ್ರೀ ದುರ್ಗೆ ತಾಯಿ ತಮ್ಮ ಪೂರ್ಣ ಶಕ್ತಿಯನ್ನು ಹೊಂದಿರುತ್ತಾರೆ ಮತ್ತು ಈ ದಿನವು ದುಷ್ಟತೆಯ ಮೇಲೆ ಶಿಷ್ಟತೆಯ ಗೆಲುವನ್ನು ಪ್ರತಿನಿಧಿಸುತ್ತದೆ. ಹಾಗಾಗಿಯೇ ಮಾಸಿಕ ದುರ್ಗಾಷ್ಟಮಿಯನ್ನು ಆಚರಿಸಲಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಈ ಮಂತ್ರದಲ್ಲಿ ಮಂದವಾಸರೆ ಅನ್ನುವ ಶಬ್ದ ಬಂದಿದೆ, ಮಂದವಾಸರೆ ಎಂದರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಡಿ ಶನಿವಾರ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ನಟರಾಜ್ ಬಿವಿ. ನಟರಾಜ್ ಬಿವಿ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಇದು ಯಾವ ಮಾಸದ ದುರ್ಗಾಷ್ಟಮಿ? ಎ ಮಾರ್ಗಶೀರ್ಷ ಮಾಸದ ದುರ್ಗಾಷ್ಟಮಿ, ಬಿ ಪುಷ್ಯ ಮಾಸದ ದುರ್ಗಾಷ್ಟಮಿ, ಸಿ ಆಷಾಢ ಮಾಸದ ದುರ್ಗಾಷ್ಟಮಿ, ಡಿ ಚೈತ್ರ ಮಾಸದ ದುರ್ಗಾಷ್ಟಮಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಾಸಿಕ ದುರ್ಗಾಷ್ಟಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ದುಂ ದುರ್ಗಾಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಕುಂಕುಮದ ಡಬ್ಬಿಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಕುಂಕುಮದ ಡಬ್ಬಿಯನ್ನು ಖರೀದಿಸಬಹುದು. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಯತ್ ಪೃಚ್ಛಸಿ ಪರಂ ಪುಣ್ಯಂ ತತ್ತೇ ವಕ್ಷ್ಯಾಮಿ ಕೌತುಕಾತ್ ಮಾತಾ ಮೇ ಲೋಕಜನನಿ ಹಿಮವನ್ನಗಾ ಸತ್ತಮಾತ್ ಮೇನಾಯಾಂ ಬ್ರಹ್ಮವಾದಿನ್ಯಾಂ ಪ್ರಾದುರ್ಭೂತಾ ಹರಪ್ರಿಯಾ. ಯತ್ ಪೃಚ್ಛಸಿ ಪರಂ ಪುಣ್ಯಂ ತತ್ತೇ ವಕ್ಷ್ಯಾಮಿ ಕೌತುಕಾತ್ ಮಾತಾ ಮೇ ಲೋಕಜನನಿ ಹಿಮವನ್ನಗಾ ಸತ್ತಮಾತ್ ಮೇನಾಯಾಂ ಬ್ರಹ್ಮವಾದಿನ್ಯಾಂ ಪ್ರಾದುರ್ಭೂತಾ ಹರಪ್ರಿಯಾ. ಯತ್ ಪೃಚ್ಛಸಿ ಪರಂ ಪುಣ್ಯಂ ತತ್ತೇ ವಕ್ಷ್ಯಾಮಿ ಕೌತುಕಾತ್ ಮಾತಾ ಮೇ ಲೋಕಜನನಿ ಹಿಮವನ್ನಗಾ ಸತ್ತಮಾತ್ ಮೇನಾಯಾಂ ಬ್ರಹ್ಮವಾದಿನ್ಯಾಂ ಪ್ರಾದುರ್ಭೂತಾ ಹರಪ್ರಿಯಾ. ಯತ್ ಪೃಚ್ಛಸಿ ಪರಂ ಪುಣ್ಯಂ ತತ್ತೇ ವಕ್ಷ್ಯಾಮಿ ಕೌತುಕಾತ್ ಮಾತಾ ಮೇ ಲೋಕಜನನಿ ಹಿಮವನ್ನಗಾ ಸತ್ತಮಾತ್ ಮೇನಾಯಾಂ ಬ್ರಹ್ಮವಾದಿನ್ಯಾಂ ಪ್ರಾದುರ್ಭೂತಾ ಹರಪ್ರಿಯಾ. ಯತ್ ಪೃಚ್ಛಸಿ ಪರಂ ಪುಣ್ಯಂ ತತ್ತೇ ವಕ್ಷ್ಯಾಮಿ ಕೌತುಕಾತ್ ಮಾತಾ ಮೇ ಲೋಕಜನನಿ ಹಿಮವನ್ನಗಾ ಸತ್ತಮಾತ್ ಮೇನಾಯಾಂ ಬ್ರಹ್ಮವಾದಿನ್ಯಾಂ ಪ್ರಾದುರ್ಭೂತಾ ಹರಪ್ರಿಯಾ. ಯತ್ ಪೃಚ್ಛಸಿ ಪರಂ ಪುಣ್ಯಂ ತತ್ತೇ ವಕ್ಷ್ಯಾಮಿ ಕೌತುಕಾತ್ ಮಾತಾ ಮೇ ಲೋಕಜನನಿ ಹಿಮವನ್ನಗಾ ಸತ್ತಮಾತ್ ಮೇನಾಯಾಂ ಬ್ರಹ್ಮವಾದಿನ್ಯಾಂ ಪ್ರಾದುರ್ಭೂತಾ ಹರಪ್ರಿಯಾ. यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात् मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया। यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगा सत्तमात्। मेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया।